ध्यायेयन्नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पज्वलाङ्गं परशुमृगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममर्गणैर्व्याघ्रकृतिं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। ओम श्री गणेशाय नमः। हरिः ओम मा गणानां त्वा गणपति गुंहवामहे प्रियाणां त्वा प्रियपति गुंहवामहे निधीनां त्वा निधिपति गुंहवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम् गायत्री त्रिष्टुप् जगत्यनुष्टुप् पङ्क्त्या सह बृहत्तिष्णिहा काकुब्सूचिभिः शम्यं तत्वा द्विपदा जाश्च चतुःपदा त्रिपदा जाश्च खड्पदाः अभ्यछन्दा जाश्च सछन्दाः सूचिभिः शम्यं तत्वा सह स्तोमाः सह छन्दस आवृतः सह प्रमारिखयः सप्तदैव्याः पूर्वेखां पन्थामनुदृश्य अन्वालेभिरेरथ्यो नरसमिन्न ॐ जजाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तथैवैति दूरं गमन् ज्योतिखां ज्योतिरेकां तन्मे मनः शिवसङ्कल्पमस्तु जेन कर्माण्यपसो मनीखिणो जन्मे कृणवं तद्विदथे खुधीराः जत्पूर्वं चक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु जत्पज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासो तस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु जेनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं वा जेन जन्यस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन्निरिचः सामजजोगुंखि यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्म्योश्चित्तगुं सर्वमोदं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरश्वानिव जन्मनुष्यान् मरुत्यान् नेनीयते भीषुभिर्वाजिन इव हृत्प्रतिष्ठा जदजिरं जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ओम।